ओम श्री गुरुभ्यो नमः हरि ओम आगमार्थं देवानागमनार्थं रक्षतां गुरुघण्टारवन्नित्यं देवतास्वादनाञ्चनम् एष रक्षो हर श्रीबान्धवादविनाशः अनेन घण्टामत्कृतमारयेत् तामरोहरं देहो देवालयः प्रोक्तो देवो देवस्वाटवः विजयज्ञानमाल्यं रोहं भावेन पूजयेत् उत्तप्तोज्ज्वलकाञ्चनेन रचितं तुङ्गाङ्गरङ्गस्थलं शुद्धस्फाटिकवृत्तिका विलसते स्तम्भैश्च हैमैश्वैः रत्नराजखचिते शोभामहीमण्डितेः तत्रान्यैरविचित्रशृङ्गधवले प्रोद्भासति स्वस्तिः मुक्ताजालविरम्भ्रमण्डपयुते नानार्थविरम्भदेष्टकलशीरत्तन्द्रोभावकं माणिक्योज्ज्वलदीपदीप्यरचितैः लक्ष्मीविलासात्मनं ध्यायेन्मण्डपमूर्तरेषु कलशैः एवं सारकः मण्डपं ध्यात्वा द्वारपालकपूजां करिष्ये। ओं पूर्वद्वारे द्वारश्रीमहाधात्रे विधात्रे दक्षिणद्वारे द्वारश्रीर्मा तन्दान्मा प्रतन्दार्वः पश्चिमद्वारे द्वारश्रीर्मा जजान्मा विजयान्वः उत्तरद्वारे द्वारश्रीर्मः शङ्खनिधये नमः पुष्पनिधये नमः द्वारपालकपूजां समर्पयामि। ओं भीं परमात्माद्विषेदगुरुपारम्यक्रमेण स्वगुरुपादां यावत्ता प्रणौमि आसनमन्त्रस्य पृथिव्याः मेरुपृष्ठऋषिः सुतलं छन्दः कूर्मो देवता आधारशक्तिकमलासनाय नमः पृथ्वीत्वयादृता देवित्वमष्टुनादधा पञ्चधारयमान् देवी पवित्रं गुरुडासनं कूर्मासनाय नमः अपसर्पन्तु ते भूता ये भूता भूमि संस्थिताः ये भूता विघ्नकर्तारस्तेन संवाचिनः तीक्ष्णतमश्रमः आकाजा कल्पान्तधारोपमा भैरवाय नमः शुद्धमर्त्यान्धातुमर्हसै अपक्रामन्तु भूताद्या सर्वे ते भूमिभारकाः सर्वेषां विरोधेन ब्रह्मकं समारभे। ओं शं ब्रं ब्लं यं अस्त्राय ओं गुरुभ्यो नमः गणपतये नमः दुर्गाजीवाक्षं क्षेत्रपालार्मसं सरस्वती मातं परमात्मने नमः प्रणवस्य परब्रह्म ऋषिः गायत्री छन्दः परब्रह्म परमात्मने नमः प्राणायामे विनियोगः ओं भूः ओं भुवः ओं सुवः ओं वः ओं इन्द्रः ओं तवः ओं सत्यम्। ओम आपो ज्योतिरसोवरं ब्रह्मभूत्वस्वरों ओं नमो नारायणाय गंगाद्या सर्वतीर्थाः सन्निहिताः सन्तु श्रीगंगे श्रीभागीरथे तच्छञ्जोरावृणी वहे गातुं विज्ञाया गातुं यज्ञमृतरीवे स्वस्तिरस्नः स्वस्तिर्मानुरेभ्यः ऊर्ध्वञ्जिगातु भयशतमुण्डोऽस्तिपदे सञ्चतुष्पदे ओं शान्तिः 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 आत्मशरीरभ्यस्तु ओं गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु कलशदेवताभ्योर्मा ध्यान आवाहनादि षोडशोपचार पूजा समर्पयामि। आत्मने नमः अन्तरात्मपरमात्मने नमः गन्धपुष्पाक्षतधूपदीपनिवेद्य नमस्कारादि सर्वोपचार पूजा समर्पयामि। स्वदक्षिणदिग्भागे भूमौ चतुस्रमण्डलं कृत्वा व्यापकमण्डलाय नमः इति सम्पूज्य रक्षान्तमाधारं शङ्खं निधाय ओम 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 इति प्रणवेन जलमापूर्य शङ्खाय नमः चक्राय नमः क्षं नरषि भव क्षम् अमृते भव शङ्खं चन्द्रार्कदैवत्यं मध्ये प्रणदेवता पृष्ठे प्रजापतिस्तत्राग्रे गङ्गासहस्रे पाञ्चजन्यायत्मगर्भाय देभिः तन्नशङ्करौर्याद पाञ्चजन्यायत्मगर्भाय देभिः तन्नशङ्करौर्याद पाञ्चजन्यायत्मगर्भाय देभिः तन्नशङ्करौर्याद शङ्कतीर्थं कलशोदकेक्षिभ्य देवस्य मूर्ध्निस्त्रिः प्रोक्ष्य पूजोपकरणं सम्प्रोक्ष्य आत्मनं प्रोक्ष्य शङ्खमध्यस्य दन्तोजं भ्रामितं केशोपरि अङ्गलग्नमनुष्याणां ब्रह्महत्यायुतं दहेत्। भूदीपदेवीरूपस्थं कर्मसाह्यैः विघ्नकृत यावत् कर्मसमाप्तिः स्यात् तावत् त्वं भव दीपाधारचन्द्रा नमः महालक्ष्मी नमः षोडशोपचारपूजां समर्पयामि। क्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनौ ध्यायेत् सर्वघ्नोपशान्तरे करिष्यमाणकर्मणः निर्विघ्नेन परिसमाप्त्यर्थं श्रीमहागणपतिप्रसादसिद्ध्यर्थं महागणपतिपूजां करिष्ये। ओं गणानान्त्वा गणपतिं भवामहे कविं कवीनमुपश्रवस्तं ज्येष्ठनाथं ब्रह्मणां ब्रह्मणस्पद आनश्वन्नोतिभिः ओं भूर्भुवस्वरों श्रीमन्महागणाधीशम् आवाहयामि। आवाहितमहागणाधीश्वरः ओं सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णकाय नमः लम्बोदराय नमः विकटाय नमः विघ्नराजाय नमः गणाधिपाय नमः धूम्रकेतवे नमः गणाध्यक्षाय नमः फालचन्द्राय नमः गजाननाय नमः महागणपते नमः। द्वादशनामपूजां समर्पयामि। महागणपते मध्याह्नम् आवाहनं पात्रम् अर्घ्यम् आचमनं स्नानं करिष्ये। स्नानं वस्त्रो धूपमाघ्रापयामि। वनस्पतिरथोत्पन्नो गन्धाढ्यो धूपोत्तमः आग्रे च सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। धूपमाघ्रापयामि। धूरसि धूर्धूर्वन्तं तन्धोर्वजं वजन्धोर्वामः धूपमाघ्रापयामि। साध्यं त्रिवर्तसंयुक्तमन्त्रिणा ज्योतिषं मया सङ्ग्रहाणदेवेशाः दीपं दर्शयामि। नैवेद्यार्थे विश्वामित्र ऋषिः गायत्री छन्दसविधादेवता
तत्सवितुर्वरेण्यं भर्गो देवश्रीमहेति योजो गौर्यात् सममृती भव सत्यं त्वर्तेन परिषिञ्चामि महागणपतये नमः निवेद्यार्थैरं कदलीफलन्दमहानिवेद्य निवेदयामि अमृतमस्तु अमृतोपस्मृतये स्वाहा प्राणाय स्वाहा अपानाय स्वाहा ज्ञानाय स्वाहा उदानाय स्वाहा वानाय स्वाहा घणे स्वाहा मध्ये मध्यमर्माणि महागणपतये नमः समर्पितकदलीफलन्दमहानिवेद्यं विसर्जयामि कुम्भोदराय नमः तृप्तिरस्तु सकलाराधनैश्वर्तिनमस्तु क्षेत्रस्याधिपतिं प्रार्थयेत् ॐ क्षेत्रस्य पतिनामयकं हिते देवजामते तामश्वं पोषयत्नाकरोपणातीर्षे क्षेत्रपालाय नमः वास्तोस्त्रे प्रतिजानी शिस्वान् स्वामेतो अनमेवोपमानः यत्त्वमहे प्रतिनोदुरस्वन् एतत्पदे अमेवहावास्तोस्त्रे विश्वारूपाण्याभिहन् तथा आसुषेव एदनः गणपतिक्षेत्रपालवास्तोष्पतिभ्यां नमः प्रार्थयामि नमस्करोमि हिरण्यगर्भस्समवृतराग्रे भूतस्य जातप्रदेकासेन सदाधार पृथिवीन्द्यामुदेवाङ्गस्मै देवाय हविषा विधेमा सुवर्णपुष्पदक्षिणां समर्पयामि ॐ सुमुखश्चैकरन्तश्च कविलो गजकर्णकः लम्बोदरश्च विगणो विघ्नराजो गणाधिपः धूम्रकेतुर्गणाध्यक्षः पालचन्द्रो विदाननः द्वादशीतानि नामानि प्रेषुर्यार्वि विद्यारम्भे विवाहेर्प्रवेशे ऋकमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्यते शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनो ध्यायेत् सर्वविघ्नोपशान्तरे ओं स्वस्ति श्रीकृष्णकृष्णाद्य भगवतो महापुरुषस्य वासुदेवस्य विष्णोराज्ञया प्रवर्तमानस्य ब्रह्मणः द्वितीयवरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादैरम्भोदीपे भारतवर्षे भरतखण्डे महामेरोर्दक्षिणे पार्श्वे गोदावर्याः गोकर्णमण्डले शालिवाहरशकवर्षे बौद्धावतारे अस्मिन् वर्तमानेन व्यावहारिके प्रभवादिसंवत्सराणां मध्ये क्रोधिनाब्रह्मत्सरस्य दक्षिणाजने वर्षऋतौ भाद्रपदमासे शुक्लपक्षेद्याद्विजायां तिथौ वासरस्तु बृहस्पतिवासरयुक्तायां शुभवार शुभयोग शुभकरण शुभतिथि शुभनक्षत्रयुक्तायाम् एवं गुणविशेषणविशिष्टायां शुभतिथौ मम उपात्तदुरितक्षेद्वारा श्रीपरमेश्वरप्रीत्यर्थम् अनादि अविद्यावासरया प्रवर्तमाने अस्मिन् महति संसारचक्रे विचित्राभिः कर्मगतिभिः विचित्रासु अनेकासु पशुपक्षिमृगादियोनिषु पुनः पुनः अनेकधा जनित्वा केनाभिमुण्डकर्मविशेषण इदानीन्तनमनुष्ये जन्मविशेषं प्राप्तवतोः यल्लप्पहूवने नामधेयस्य मनोसोर्कृते जातस्य मनोज नामधेयस्य पुब्बानकृते जातस्य उषा नाम्याः कृतिकानकृते जातायाः किरणकुमार नामधेयस्य वृजनानकृते जातस्य आकाश नामधेयस्य मेषराशौ जातस्य चन्दन नामधेयस्य मीनराशौ जातस्य रामचन्द्रबल्लाल् नामधेयस्य अश्विनीनकृते जातस्य नीलम्बा नाम्याः कृतिकानकृते वृषभराशौ जातस्य जातायाः श्रुति बवलष्टि हिमखण्डि नामधेयस्य श्रवणानकृते मकरराशौ जातस्य सुप्रिया इण्डन् नामधेयस्य मूलानक्षत्रे धनुराशौ जातस्य सविता नाम्याः मूलानक्षत्रे धनुराशौ जातायाः शशिकुमार नामधेयस्य स्वातिनक्षत्रे तुलाराशौ जातस्य शरत्कुमार नामधेयस्य मकरराशौ जातस्य अश्विनीनक्षत्रे यशस्विनी नाम्याः अनुराधानक्षत्रे वृश्चिकराशौ जातायाः अभिषेक नामधेयस्य शर्विणानक्षत्रे कुम्भराशौ जातस्य सर्वेषां सह कुटुम्बानां क्षेमस्थैर्यवीर्यजाजुरारोग्य ऐश्वर्यावृद्ध्यर्थं धर्मार्थकाममोक्षाख्य चतुर्विधफलपुरुषार्थसिद्ध्यर्थं समस्तविधसौभाग्यप्राप्त्यर्थं सर्वेषाम् आस्तिकभक्तमहाजनानां सपुत्रः पुत्रिकयोः सभ्रातृकयोः साश्रितबन्धुजनवर्गयोश्च जन्माभ्यासात् जन्मप्रभृति एतत्क्षणपर्यन्तं बाल्ये वयसि कौमारे यौवने वार्धकेषु च जाग्रत्स्वप्नौ सुषुप्ति अवस्थासु मनोवाक्कायकर्मेन्द्रियज्ञानेन्द्रियव्यापारैः कामक्रोधलोभमोहमदमात्सर्यादिभिः सम्भावितानाम् अस्मिन् जन्मनि पूर्वजन्मनि जन्मजन्मान्तरेषु च ब्रह्महत्यासुरापानस्पर्णस्तेज गुरुतल्पगमन उद्भूतानां समरूपपातकानां निक्षिप्तायाः शरणागतायाः प्रपराजितायाः संसर्गनिमित्तानाम् असत्प्रतिग्रह वृक्षच्छेदधान्यरोप्यवरुस्तेजशूद्रप्रेष्यत्व अन्त्यहीनसख्य सुतत्यागदार विक्रय मातृद्रोह पितृद्रोह गुरुद्रोह स्वामिद्रोह कृतघ्नत्वनिष्ठुरभाषण क्षेत्रहरणादि आतदाजित्वदोषपरिहारार्थं दत्तापहरण प्रेष्यत्वविघातन परवञ्चन परनिन्दन परधन परदारापहरण मांसादि निषिद्धभक्षणनिमित्तानां कार्यहस्त्यपञ्चमहायज्ञादि आकरणनिमित्तानां महापातकानाम् अतिपातकानाम् उपपातकानां समपातकानां सङ्कलीकरणानां मलिनीकरणानाम् अपात्रीकरणानां जातिभ्रंशकरणानां प्रकीर्णकानां जाग्रह सकृत्कृतानाम् अज्ञानतश्च अभ्यस्तानां निरन्तराभ्यस्तानां चिरकालाभ्यस्तानाम् एवं नवानां नवविधानां बहूनां बहुविधानां
सर्वेषां पापानाम् अपनोदनार्थं महादेवादीनां प्रसारसिद्ध्यर्थम् आदित्यात्मक श्रीरुद्रप्रसारसिद्ध्यर्थं शरीरे वर्तमानवर्तिष्यमाण समस्तरोगपीडपरिहारद्वारा क्षिप्र आरोग्यसिद्ध्यर्थम् इष्टदेवता कुलदेवता प्रसारसिद्ध्यर्थं प्रसादेन करिष्यमाण कर्मणः अतिशय फलसिद्ध्यर्थं परे कृतक्रियमाण करिष्यमाण सकल मन्त्रतन्त्रयन्त्र औषध विषचूर्ण प्रयोगकृत्याजनित सकल उपद्रवशान्त्यर्थम् आध्यात्मिक आदिदैविक आदिभौतिक नवनवजनित तापत्रय निवृत्त्यर्थं गृहे वसतां विपदां चतुष्पदां च नीरोग्यशतायुष्यसिद्ध्यर्थं पुत्रपौत्रधनधान्यतेजो लक्ष्म्यादि सकल सम्पत्समृद्ध्यर्थं श्रीबसवेश्वरक्षेत्रे सान्निध्याभिवृद्धिपूर्वक नित्योत्सव पक्षोत्सव मासोत्सव संवत्सरोत्सवादीनां दिने दिने अभिवृद्ध्यर्थं श्रीबसवेश्वरक्षेत्रे सङ्कल्पित जीर्णोद्धारकार्यः निर्विघ्नेन प्रतिमाप्त्यर्थं श्रीबसवेश्वरस्य पूर्ण अनुग्रहप्रदानसिद्ध्यर्थं श्रीपरमेश्वरप्रीत्यर्थं बसवेश्वरसन्निधौ अतिरुद्रमहाजागमः प्रायश्चित्तमङ्गलशिवाराधनं च अक्षरकोटिजपयज्ञाराधनं कर्म करिष्ये निर्विघ्नेन प्रतिमाप्त्यर्थं वेदोक्तगणपतिप्रार्थनं करिष्ये ॐ गणानां त्वा गणपतिं भवामहे कविं कवीनमुपमश्रवस्त्वं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनश्वन्नोतिभिस्सीर्धाधनं नमो प्रातपरजय नमो गणपतये नमः प्रमथपरजय नमस्ते स्तुलम्बोदराजीकरन्ताय शिवसुताय श्रीवरदमूर्तये नमः महागणपतये नमः प्रार्थनां समर्पयामि ॐ नमो हिरण्यवाहवेशेन्नान्देतिशान्तवरदये नमो नमो वृक्षेभ्यो हरिकेशेभ्यो पशूनामृतये नमो नमः स्वस्मिन्राजपृषीपदेपथीनामृतये नमो नमो हरिकेशायोपवीतने पुष्टामृतये नमो नमो भवत्येति जगदमृतये नमो नमो रुद्राजात्ताविने क्षेत्राणमृतये नमो नमः सूताजाहञ्चाजवनानां पतये नमो नमो रोहिताजस्थपतये विख्यातामृतये नमो नमो मन्त्रिणे भाविदाख्यातामृतये नमो नमो भुवन्तदेवारिवस्कृतायौषधेनामृतये नमो नमः उच्चैर्घोषाजाक्रन्ददेवर्तीनां पतये नमो नमः कृष्णवीतादिनामतेस्तनां पतये नमः नमः सहमानाजनव्याधिनाव्याधिनीनामृतये नमो नमः कुकुभाय निषङ्गिणे एतानामृतये नमो नमः निषङ्गिन इषुधिमते तस्करानामृतये नमो नमः वञ्चते परिवञ्चते स्ताजोनामृतये नमो नमो निचैरवे पुदनाजारण्यातामृतये नमो नमः श्रीगामिभ्यो दिघागुंसद्भ्यो मुष्कदामृतये नमो नमो शिवभ्यो नक्तञ्जरद्भ्यः प्रगन्तानामृतये नमो नमः उष्णीषणे गिरिचराजकुलुञ्चानामृतये नमो नमः इषुमद्भ्यो तन्माविभ्यस्तवो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यस्तवो नमो नमः राजत्सद्भ्यो विसृजद्भ्यस्तवो नमो नमो स्थिद्भ्यो विद्युद्भ्यस्तवो नमो नमः आसीनेभ्यश्च दानेभ्यस्तवो नमो नमः सुभद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो तावद्भ्यस्तवो नमो नमः सभाभ्यस्वाभरिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यस्तवो नमः नमः आव्याधिनेभ्यो इन्द्रेभ्यस्तवो नमो नमः उगणाभ्यस्त्रिगृहेभ्यस्तवो नमो नमः क्षेभ्यो क्षपतिभ्यस्तवो नमो नमः व्रातेभ्यो व्रातपतिभ्यस्तवो नमो नमः गणपतिभ्यस्तवो नमो नमः रूपेभ्यो विश्वरूपेभ्यस्तवो नमो नमः महद्भ्याक्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यस्तवो नमो नमः सेनाभ्यस्तेनानिभ्यस्तवो नमो नमः क्षत्रिभ्यः संग्रहेतभ्यश्च वो नमो नमः सक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः संयुक्तेभ्यो निषादेभ्यश्च वो नमः ईशवृद्भ्यो तन्मगृद्भ्यश्च वो नमो नमः मृगजभ्यश्च वो नमो नमः श्वभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः प्रवर्तिने च विप्लवेदाय नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिवविष्टाय च नमो पीठस्थमाय च शपदये च नमो अह्रस्वाय च वामनाय च नमो बृहते च वर्षीयते च नमो वृद्धाय च संवत्सरे च नमो अग्रिजाय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्रजाय च शीघ्राय च नमः ऊर्जाय च वसुन्धाय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च वरदाय च नमो मध्यमाय च वृद्धाय च नमो दक्षिणाय च बुद्धिजाय च नमः स्वोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उरुर्याय च खल्याय च नमः श्लोक्याय च सान्याय च नमो ज्ञाय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आसुरेणाय च आसुरसाय च नमः शूराय च वभिन्दते च नमो वर्मिणे च वरोधिने च नमो बिल्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दन्दुभ्याय च हञ्जाय च नमो दुष्टमे च प्रवृषाय च नमो दूताय च प्रहिताय च नमो निहिङ्गणे च श्रुते च नमस्तेक्ष्णे च वेतायुधने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च वत्याय च नमः कात्याय च नीत्याय च नमः सूत्याय च सरस्याय च नमो राज्याय च वैसन्ताय च नमः कूप्याय च रात्याय च नमो वर्षाय च वर्षाय च नमो मेघ्याय च विद्युत्याय च नमः एभ्याय च नमो वात्याय च रेत्याय च नमो वास्तव्याय च
वास्तुपाय च नमस्तोमाय च रत्नाय च नमः साम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रेवथाय च दूरेवथाय च नमो हरीयसे च नमो मुख्येभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे तमजो भवे नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च पुण्याय च नमः पारिज्याय च नमः प्रतरणाय च उत्तरणाय च नमः आतार्याय च अनाद्याय च नमः षष्ट्याय च भेन्याय च नमः चतुर्थ्याय च प्रवाह्याय च नमः इरण्याय च प्रपथ्याय च नमः किंशिला दक्षिणाय च नमः कप्रतये च पुरस्ते नमो गोष्ठ्याय च गृह्याय च नमस्तत्याय च गेष्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेष्ठ्याय च नमः पागुंसभ्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय डोर्प्याय च नमः ऊर्व्याय च सूर्याय च नमः पर्ण्याय च पर्णशद्याय च नमो गुणमाणाय च विघ्नते च नमः आखिरते च प्रखिरते च नमो किरिकेभ्यो देवानागंसदेभ्यो नमो क्षीणकेभ्यो नमो विचिन्मत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः ॐ शान्तिः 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 ॐ सहस्राणि सहस्रधा बाहुवोस्तव हेरजः तासामीशानो भगवः प्राचीनामुखाकृति सहस्राणि सहस्रशोजे रुद्राणि भूम्यां तेषागं सहस्रजोतनेव धन्वार्मसि ॐ भूर्भुवस्वरों साम्बसदाशिवरुद्रान् आवाहयामि आवाहित साम्बसदाशिवरुद्रान् ध्यानं समर्पयामि आवाहनं समर्पयामि पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनं समर्पयामि स्नानं करिष्ये ॐ नमो भगवते रुद्राय हरिः ॐ नमस्ते रुद्रमन्यव उतोदशे नमः नमस्ते अस्तनन्दने बाहुभ्यां कृते नमः यात शिवतमादिवं बभूवते नमः शिवाचरव्या यातवतजानो रुद्रभजा याते रुद्रशिवा तनोर्होरापापकाशिनी सजानस्तनवासन्तमजा गृहन्ताभिताकशीः यामिषं गृहन्तहस्तेव पुरुषस्तवे शिवाङ्गिरित्रतां कुर्माहिकं सेः पुरुषं जगत् शिवेन वदसा त्वा गिरिशाच्छापदामसि यथा नः सर्वमिद्यगरयक्ष्मकं सुमनास अध्यवोतदेवक्ता प्रथमो दैव्योऽभिषेकस्वर्वान् सर्वास्तदातुधान्यः असौ यस्ताम्रो अरुण उत बभ्रुसमङ्ग्रः चेते मागं रुद्रा अभितो लिक्षुशिरा सहस्रशोमी अगम्भेडजीवः असौ यो वसत्पदनीलग्रीवौलोकितः उदैनं गोपादृन्नदहार्यः उदैनं विश्वाभूतार्यः नमो अस्तनीलग्रीवादितः साक्षान् विषुषे अथो जय अस्त्रत्वानोहन्तेभ्यो करं नमः प्रमुञ्चतं मनस्वजोरार्थजोर्जां याश्रयहस्तैरवः पराता भगवोप अपतत्यधनस्त्वकं सहस्राक्षरेषुल्यादां मुखाशिवो स्वराभव विद्यं धनुष्कवर्तिनोविजल्योपाणवागम् उत अनेषं दस्येरव आहुरस्निषं गतिः याते हेतर्मेषुष्टभहस्तेव भुवनेतरोः यास्मान् विश्वतस्तुमयक्षता परिभुजा नमस्ते स्वादिधा जानादितायिष्ठवे उवाभ्यां बाहुभ्यान्तवधन्दरे परिते धन्दनो हेतुरस्तां वृणक्तो विश्वः अथो जयिषु चित्तवारे हस्तन्विरहितं सम्भवे नमः नमस्ते भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकाराय कालाग्निरुद्राय कण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय वर्चन्द्राय श्रीमन्महादेवाय नमः नमो षण्डबाहवे सेताञ्जेतिशान्तप्रदे नमो नमः वृक्षेभ्यो हरिकेशेभ्यो पशूनां नमो नमः स्वस्मिन्राज विषीमते पथीनामृते नमो नमो वक्रोषार्वत्यादनेन्तामृते नमो नमो हरिकेशायो भविदने पुष्टामृते नमो नमो भवस्हेत्री जगतामृते नमो नमो रुद्राजाताविने क्षेत्राणां पतये नमो नमः सूताजाहञ्जान्वनामृते नमो नमो रोहिताय स्थपतयक्षाणामृते नमो नमो मन्त्रिणे पाण्डवाक्षाणामृते नमो नमो भुवन्तदेवार्यस्नाजोषधीनामृते नमो नमो श्रीघोषाय क्रन्दते पत्नीनामृते नमो नमः कृष्णभीताजिधामते नमः नमः सहपानाय व्याधनीनामृते नमो नमः ककुभाय निषङ्गिणे स्वेदानामृते नमो नमो निषङ्गिण ईश्वरिमते तस्करानामृते नमो नमो वञ्चते परिवञ्चते स्त्राजूनामृते नमो नमो निचैरवे प्रजनायारण्यानामृते नमो नमः श्रीकादिभ्यो दिघागुम्भ्यो वक्षदामृते नमो नमो सुमभ्यो नक्तञ्चरद्भ्यः प्रगन्तानामृते नमो नमः स्नेषैर्विदानुकुलिन्तानामृते नमो नमः ईश्वभ्यो दन्वाभिभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आदच्छद्भ्यो विदुभ्यश्च वो नमो नमः सिद्धो विद्युद्भ्यश्च वो नमो नमः आसीनेभ्यश्च दानेभ्यश्च वो नमो नमः स्वपभ्यो जाग्रद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो दावद्भ्यश्च वो नमो नमः सभाभ्यश्च भावनिभ्यश्च वो नमो नमः अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः आव्याधनेभ्यो विद्यन्तेभ्यश्च वो नमो नमः गुणाभ्यश्च गृहेभ्यश्च वो नमो नमः वृक्षेभ्यो
वृत्सपतिभ्यस्तभो नमो नमो व्रातेभ्यो व्रातपतिभ्यस्तभो नमो नमो गणेभ्यो गणपतिभ्यस्तभो नमो नमो रूपेभ्यो विश्वरूपेभ्यस्तभो नमो नमो महद्भ्याक्षुल्लकेभ्यश्च ओ नमो नमो रथेभ्यो रथेभ्यस्तभो नमो नमो रथेभ्यो रथपतिभ्यस्तभो नमो नमः सेनाभ्यस्तेनानिभ्यस्तभो नमो नमः क्षत्रभ्यस्सङ्ग्रहेतृभ्यश्च ओ नमो नमः सक्षभ्यो रथकारेभ्यस्तभो नमो नमः कुलालेभ्यः कन्वारेभ्यस्तभो नमो नमः कुञ्जिष्टेभ्यो निषादेभ्यस्तभो नमो नमः ईशकृभ्यो नन्मकृभ्यस्तभो नमो नमः मृगजभ्यस्वनिभ्यस्तभो नमो नमः श्वभ्यस्तपतिभ्यस्तभो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युत्तकेनाय च नमः सहस्राक्षाय च शतरन्धने च नमो गिरिजाय च शिपिविष्टाय च नमो मीठुत्तमाय च सुपदे च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीषे च नमो वृद्धाय च संवर्धने च नमो अग्रिजाय च प्रथमाय च नमः आशवेतादिनाय च नमः शीघ्रिजाय च शीभ्याय च नमः ऊर्व्याय च वसुन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च वरदाय च नमो मध्यमाय च अपकल्पाय च नमो दशन्याय च बुद्धिजाय च नमः सोऽभ्याय च प्रतिशर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च कल्याय च नमः श्लोक्याय च साम्याय च नमो वन्द्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेताय च आशुधाय च नमः शूराय च भिन्निते च नमो ब्रह्मिणे च वरोधिने च नमो भिन्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनत्याय च नमो दुष्टवे च प्रभृताय च नमो दूताय च प्रहिताय च नमो निघ्ने च सुखमते च नमस्तेक्ष्णे च वेदाग्ने च नमः स्वायुधाय च सुधन्वने च नमः सूत्याय च पथ्याय च नमः आत्याय च दीप्याय च नमः सूर्याय च सरस्याय च नमो आद्याय च वैशन्ताय च नमः कूप्याय च दात्याय च नमो वर्षाय च वृष्याय च नमो मेघ्याय च विद्युत्याय च नमः एभ्रजाय च दात्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुवाय च नमस्तोमाय च रुद्राय नमः साम्राय च दारुणाय च नमः शृङ्गाय च पशुपतये नमो उग्राय च भीमाय च नमो अग्रेवठाय च दूरेवठाय च नमो हन्त्रे च हरीसे च नमो क्षेभ्यो हरिकेशेभ्यो नमस्काराय च नमः शम्भवे च वयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तीर्थ्याय च कूल्याय च नमः पार्याय च भार्याय च नमः प्रकरणाय च उत्तरणाय च नमः आतार्याय च आद्याय च नमः शुक्राय च भेन्याय च नमः श्रीगत्याय च प्रवाक्याय च नम इरण्याय च प्रपथ्याय च नमः किंशराय च दक्षिणाय च नमः कवर्दिने च पुरस्तने च नमो गोष्ठ्याय च गृह्याय च नमः तस्याय च गेह्याय च नमः कात्याय च गह्वरेष्ठाय च नमो हृदयाय च वेष्ठ्याय च नमः पाकं हृद्याय च रदस्याय च नमः शुष्क्याय च हृत्याय च नमो लोप्याय च डोलप्याय च नमः ऊर्व्याय च ऊर्म्याय च नमः पर्ण्याय च वर्णहृद्याय च नमो प्रमाणाय च विघ्नते च नमः आक्षिरते च प्रक्षिरते च नमो क्षिरिकेभ्यो देवानागं हृदयेभ्यो नमो क्षीणकेभ्यो नमो जन्मकेभ्यो नमः आनिहृतेभ्यो नमः आमीयुत्केभ्यः द्रापे अन्धतस्परे दरिद्रन्दीललोहिता येषां पुरुषाणाम् येषां पशूनाम् अभेर्मारोपो येषां किञ्चनामवद या ते रुद्रशिवा तनो शिवा विश्वाह वेदति शिवा रुद्रस्वभेदति तदा नवजीवसे इमागं रुद्राय तवसे पत्ने क्षतद्दीनाय प्रभरामहे वतिम् यथा नश्यमसद्विपदे तदस्त्रे विष्णुं वृष्टङ्ग्रामे स्पन्दनातुरम् मृडानो रुद्रोदरो मे स्पृक्षेत्तीराय नमसा विधेवते यच्छन्दयोस्तमरुराज देविता तदश्याम तव रुद्रप्रणीतौ मानो महान्तपुतमानो अर्धकं मानो क्षन्दपुतमानो मानोपधेः पितरं मोदमातरं प्रजावानः प्रवोर्त्ररीरिषः प्राणस्तोकेतन जयमान आयुषीमानो गोसुमानो अश्वेषुरीरिषः वीरान्मानो रुद्रभाविदोधेः हृष्णन्तोरसाविधेवते आरात्ते गोघ्न उतपूर्हघ्ने क्षरद्वीराजसुन्दभस्मेते अस्तु रक्षा जनो अधिजने गोह्यधा जनश्रमेच्छद्विरहाः सुहिष्वङ्गर्तुसञ्जुवानं मृगन्नभिवहत्तमुग्रं मृडाचरित्रे रुद्रस्तमानो अन्यन्ते अस्मनिवन्तु सेनाः हरिणो रुद्रस्य हेतुर्वृणक्वरित्रेणस्तुर्मतिरघाजोः अवस्थिरामघवद्वस्तमश्वमेध्वस्तोकाय तनजाय मृडजा मीढुस्तव शिवतम शिवो न स्मरा भव परमे वृक्ष आयुधं ध्यायकृत्यं मुदार आदरविराकं बिभ्रदागहि विकिरितविलोहितनमस्ते अस्तु भगवः यास्ते सहस्रकं हेतजोद्यमस्तन्निवन्ताः सहस्राणि सहस्रा बाहुवोस्तव हेतजः तासामीशानो भगवः प्राचीनामुखाकृति सहस्राणि सहस्रशोणे रुद्राणि भूम्याम् एषाकं सहस्रजोतमेव हन्वार्मसि अस्मिन्महत्यर्णवे अन्तरिक्षे भवादि नीलग्रीवाशितिकण्ठा सर्वाधः क्षमातराः नीलग्रीवाशितिकण्ठा दिवकं रुद्रा उपश्रिताः ये वृक्षेषु नीलग्रीवा विलोहिताः ये भूतानामधिपरजोभिषिखाः सक्कपर्दिनः ये अन्येषु विद्यन्ति पात्रेषु पतोजनान् ये पथाम्बतिरक्षर ऐलप्रदाजुपतः ये तीर्थानि प्रचरन्ति गावन्तोरिषङ्गिणः एतावन्तश्च भूयागं सश्च दिशो रुद्रावितस्थिरे
तेषाकुं सहस्रजो नैव धन्वात्मसि नमोर्ध्वेभ्यो जय पृथिव्याञ्ये अन्तरिक्षे जय दिव्येषामन्तं वातो वृषभवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रदेशेभ्योर्दास्तेभ्यो नमस्ते नो प्रजन्तुतेजन् विष्णो यश्च नोद्वेष्टितं वोजम्भेर्धामी हर नमः पार्वतीपदे हर हर महादेव त्र्यम्बकं यदामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकविपबन्धनान् मृत्योर्मुक्षीयमामृतात् ये ते सहस्रमयुतं वाचा मृत्योवर्त्याजन्तवे तानि यज्ञस्य मानिनासरपारमेजामहे मृत्युवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युन्मे पाहि सदाशिवोम् ॐ शान्तिः महाभिषेक स्नानं समर्पयामि शिवं वस्त्राणि पीवसावसा तेजवोर्च्छिद्रामन्त्रोसर्गाः अवातिरतमृतान् विश्वा आरतेन मित्रावृणाशतेथे वस्त्रयुग्मं समर्पयामि यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यच्छादं पुरस्तात् आयुष्यमग्नं प्रपञ्चशुभ्रं यज्ञोपवीतं परमस्त्रीरः यज्ञोपवीतार्थे पुष्पाक्षरां समर्पयामि गन्धद्वारान्ध्रादशान्तिष्टाङ्गृहिणीम् ईश्वरेकं सर्वभूतानां तामिहोपक्लेश्यं गन्धान्धारजामि अर्चित प्रार्चित प्रियमेधासो अर्चिता अर्चन्तपुत्रिका उदपुरन्नधिष्ठस्तदा अक्षतां समर्पयामि आजनेतिपूर्वारोहन्तु पुष्पणेः तदाश्च पुण्डरीकाणि रुद्रस्य ग्रहा इमे पुष्पाणि समर्पयामि नाम पूजां करिष्ये ॐ वामाजीर्वा ज्येष्ठाजीर्वा रौद्रीर्वा कालनीर्वा करवेकरणीर्वा फलवेकरणीर्वा फलप्रवृतिन्योन्मन्येमः नवशक्तिपूजां समर्पयामि ॐ नमो भगवते सर्वभूतात्मने सकलगुणशक्तियुक्ताय योगाय योगवत्मपीठात्मने नमः स्वर्णपीठं मुप्यामि स्वात्महमस्तवजं शुद्धं तामद्य परमेश्वर हरण्यामिव हव्याशम् ऊर्जामावाहयाम्यहम् ॐ भूर्भुवस्वरं सशक्तिसाङ्गसा युधवाहसपरिवार सर्वालङ्कार श्री साम्राज्योद्धारः ॐ भूर्भुवस्वरम् आवाहयामि आवाहितो भव समस्थापितो भव सन्निहितो भव निरुद्धो भव अवगन्तितो भव प्रतिगणो भव व्याप्तो भव स्पन्दवरदो भव क्षमस्वादान्निध्यं गुरु ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् वामदेवश्रीवं कृष्णदासदादिवर्त्रो देवता बिभ्रद्दोर्भिः कुठारं मृगमभजवरो प्रसन्नो महेशः नानालङ्कारदीप्तं सरसिजनयो व्याघ्रजन्मात्रवासाः ध्येयो मुक्तापरागामृतरसकलिता त्रिप्रभः पञ्चवक्त्रः रक्षः कोटिरकोटिघटितो नरोच्चष्करोत्तुङ्गमौलिः लं पृथिव्यात्मने गन्धं प्यामि आकाशात्मने पुष्पमप्यामि वायुवात्मने धूपमप्यामि धममृतात्मने नमः नैवेद्यं प्यामि संसोमात्मने ताम्बूलमधुमप्यामि गन्धार्पिञ्चोपचारिमुद्यकलाराधनेश्वरस्तु महादेवान्महेश्वरान्म शङ्करान्मः वृषभध्वजान्मः कृत्तिवासनेर्मः कामाङ्गनासनान्मः देवदेवेशान्मः श्रीकण्ठान्मः हराय मः पार्वतीप्रदेर्मुद्रान्मः शिवानुद्वारशनामूटां समर्पयामि महागणाधीश्वरामध्यान्मावाहं धूपमाग्रापयामि वनस्पतिरथोत्तन्नो धूपोत्माग्ने सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाघ्रापयामि साध्यं प्रतिपत्संयुक्तं बन्धिना योजितं मया दीपं ग्रहाणदेवेशात्रैलोक्यविलापः दीपं दर्शयामि नैवेद्यार्थे विश्वामित्र ऋषिः गायत्री छन्दसविधा देवता तत्सवितुर्वरेण्यर्गो देवश्रीमहेति योजो प्रयातक्षममृती भव सत्यं त्वर्थेन परिषिञ्चामि संवदनादिवृद्धान्मः महागणाधीश्वरान्मः नैवेद्यार्थेनं नालिकेरखण्डं जगदलीफलं महानैवेद्यनिवेदयामि तत्सदमृतमस्तु अमृतोपस्महे स्वाहा ॐ प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा दानाय स्वाहा समानाय स्वाहा ॐ ब्रह्मणे स्वाहा कृपया परिरक्षितामध्ये अमृतपानीयं समर्पयामि संवदनादिवृद्धान्मः महागणाधीश्वराय नमः समर्पिता नालिकेरखण्डं च कदलीफलं च महानैवेद्यं विसर्जयामि तृप्तिरस्तु मंगल हीराजने नियोगः ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वैरवरवः भवे भवेनाति भवे भवस्त्वमां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः प्राणाय नमः बलवीराय नमः बलवीराय नमः
वेदोक्तकर्पूरमङ्गलनीराजगोविन्दर्शयामि रक्षान्धारयामि। ॐ गणानां त्वा गणपतिगुं भवामहे कविं कवेन उपमश्रवस्त्रम् ज्येष्ठदानं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिस्तीर्धादनं श्रीविघ्नेश्वराय नमः। ॐ नमस्तेऽस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः। यो वेदादोस्वरः प्रोक्तो वेदान्तेन प्रतिष्ठितः तस्य प्रगतरे तस्य यः परस्य महेश्वरः वेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि। यानि कानि च पापार्थमान्तर्गतानि च तानि विनश्यन्ति प्रदक्षिण पदे पदे। पापोऽहं पापकर्मात्मं पापात्मा पापसंवहत्राहि मां कृपयादेव शरणागतवत्सला प्रदक्षिणनमस्कारादि सर्वोपचारपूजा समर्पयामि। विष्णात् प्रसन्नपूजां करिष्ये। महादेवान् महेश्वरान् शङ्करान् वशवत्वान् दिवासने नमः। कामाङ्गनासनान् वा देवदेवेशान् वा श्रीकण्ठान् महाराज वा पार्वतीप्रदे नमः। रुद्रान् वा शिवान् वा प्रसन्नपूर्णप्रसन्नार्कं सुमुखाय नमः। एकदन्तान् वा कपिलान् वा गजकर्णकान् वा लम्बोदरान् वा विकटान् विघ्नान् विघ्नान् धूम्रकेतुगणाध्यक्षा वारन्दगदानदान् वा महागणपते नमः प्रसन्नपूर्णप्रसन्नार्घ्यं समर्पयामि। यस्य स्मृत्याचरामोक्त्यापूजादित्य क्रियादिषु न्यूनं सम्पूर्णतां याति सद्यो वन्दे तमच्युतम्। इतः पूर्वं प्राणबुद्धिदेहधर्माधिकारतः जाग्रत्स्वप्नसुषुप्त्यवस्थासु मनसा वाचा कर्मणास्ताभ्यां मध्यामतरेण स्ना यस्मृतं यत्कृतं यद्दत्तं यदुक्तं यदाचरितं तत्सर्वं ब्रह्मार्पणं भवतु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत्सकलं परस्मै सदाशिवाय समर्पयामि। अनेन मङ्गलशिवाराधनकर्मणा श्रीपरमेश्वरप्रीयतां तत्सद्ब्रह्मार्पणमस्तु। स्वस्ति श्रद्धां मेधां जडप्रज्ञां विद्यां बुद्धिं श्रियं ब्रह्म आयुष्यं धीरमारोग्यं देहि मे परमेश्वर। ॐ इडादेवहोन्मनुर्यज्जनेर्बृहस्पतिरुक्सामदानिषगं सृजद्विश्वे देवासु उक्तवाचः पृथिवीमातर्मामाहिकं सैर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचबुद्ध्यासकं शुश्रूषेण्यां मनुष्येभ्यस्तन्मा देवा अवन्तु शोभायै पितरोऽनुवदन्तु। ओम शांति शांति शांति। हरि ओम।